श्री आञ्जनेयस्तोत्रं महेश्वर उवाच शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्व सर्वभयापहम् सर्वकामप्रदं ऋणां हनोमत्स्तोत्रमुत्तमं तप्तकांचन सङ्काशं नानारत्नविभूषितम् उद्यभालार्कवदनं त्रिनेत्रं कुन्दलोज्ज्वलं मौञ्जीकौपीनसंयुक्तं हेमयज्ञोपवीतिनं पिङ्गळाक्षं महाकायं टङ्कशैलेन्द्रधारिणम् शिखानिक्षिप्तवालाग्रम् मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणं त्रिमूर्त्यात्मकमात्मस्तं जपाकुसुमसन्निभम् नानाभूषणसंयुक्तम् आञ्जनीयं नमाम्यहम् पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभम् पूजितं सर्वदेवैश्च राक्षसां तं नमाम्यहम् अचलाद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरस्थितं देवं नमामि कपिनायकं तप्तस्वर्णमयं देवं हरिद्राभं सुरार्चितं सुन्दरं साब्जनयनं त्रिनेत्रं तं नमाम्यहम् अष्टाक्षाराधिपं देवं हीरवर्णासमुज्ज्वलं नमामि जनतावन्द्यं लङ्काप्रासादभं जनम् अतसि पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुम् नमामि कपिनायकम् द्वादशाक्षरमन्त्रस्य नायकं, द्वादशाक्षर नायकं कुन्तधारिणम् अङ्कुशं च दधानं च कपिवीरं नमाम्यहम् त्रयोदशाक्षरयुतं सीताधुक्कनिवारिणम् पीतवर्णं लसत्कायं भजे सुग्रीवमन्त्रिणम् मालामन्त्रात्मकं देवं चित्रवर्णं चतुर्भुजं पाशां कुशाभयकरं द्रुतटङ्कं नमाम्यहं सुरासुरगणैः सर्वैस् संस्तुतं प्रणमाम्यहम् एवं नरो नित्यं सर्वपापैः प्रमुच्यते प्राप्नोति चिन्तितं कार्यं शीघ्रमेवान संशयः इत्युमासंहितायाम् आञ्जनेयस्तोत्रं सम्पूर्णम् నా వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి ఓం శ్రీ హనుమతే నమహాని కామెంట్ చేయండి జై శ్రీరామ్ మరిన్ని మంత్రాలు వీడియోలు పురాణాలు కథల కోసం నా వీడియో కింద డిస్క్రిప్షన్లో మీరు వీక్షించగలరు